हरि ओं नमः सर्वेभ्यः। अद्य श्रीमद्भगवद्गीतायाः प्रथमभागस्य 10मं दिनम् एकविंशतितमः श्लोकः। ऋषिकेशं तदा वाक्यम् इदमाह महीपते। अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयमेच्युत। अस्तु, अत्र पदच्छेदः। ऋषिकेशं तदा वाक्यम् इदम् आह महीपते सेनयोः उभयोः मध्ये रथं स्थापय मे अच्युत। पुनः अत्र ऋषिकेशं तत्र अनुस्वारसन्धिः भवति। अन्यत्र पुनः सेनयोः उभयोः तत्रापि रेफादेशः भवति। सेनयोरुभयोर् इति पुनः उभयोः मध्ये तत्रापि रेफादेशः भवति विसर्गस्य। रथम् इत्यत्र अनुस्वारसन्धिः। अत्र मेच्युत इत्यत्र पुनः तत्र सन्धिकार्यं भवति, तेन अकारस्य लोपः भवति इति दृष्टम्। ऋषिकेशशब्दं वयं जानीमः पूर्वतनश्लोके एव। ऋषिकानाम् ईशः ऋषिकेशः इति। वस्तुतः अस्मिन् प्रसङ्गे वस्तुतः ऋषिकेशशब्दः प्रयुज्यते। वस्तुतः अत्र 20तमश्लोकादारभ्य अग्रिमेषु केषुचित् श्लोकेषु 24तमपर्यन्तं वा अग्रे अपि किञ्चित् प्रयुज्यते। यतः तत्र ऋषिकानाम् ईशः इति उच्यते। सो ही इस् द कंट्रोलर ऑफ ऑल द इन्द्रियास् इति अर्थः, सामान्य अर्थः। अत्र ऋषिकानाम् ईशः अस्ति इति कारणेन सः सर्वेषां ऋषिकानाम् ईशः इति तत्र दृश्यते। सो ही इस् द लॉर्ड ऑफ ऑल द इन्द्रियास्। अत्र सर्वेषां नाम सर्वेषाम् अन्येषाम् इन्द्रियाणामपि ईशः इति दृष्टं मया। अतः तत्र विशेषः कः इति चेत् अन्तःकरणमपि ऋषिकं भवति। वस्तुतः अत्र अन्तःकरणमपि इन्द्रियं भवति, तस्य अपि ईशः अयमेव। तथा अन्येषां सर्वेषामपि अन्तःकरणानामपि ईशः अयम्। अतः तत्र अन्तःकरणे यद् प्रवर्तमानमस्ति तदपि अयं जानाति इत्यपि अर्थः भवति तत्र। एतद् वस्तुतः किमर्थम् अत्र येषु श्लोकेषु प्रयुज्यते इति चेत् अत्र येषु श्लोकेषु वस्तुतः अर्जुनः सेनयोः उभयोः मध्ये रथं स्थापय इति वदति। सो वस्तुतः ऋषिकेशः जानाति स्थापनात् परं किं भवति इत्येतत् सः जानाति। तत्र शोकमोहादि भावाः तत्र उत्पद्यन्ते अर्जुने, एतत् सर्वं सः जानाति। अतः एव तत्र ऋषिकेशशब्दप्रयोगः इति अधः केचन व्याख्यानेषु वदन्ति। अस्तु, इदानीम् अत्र अन्वयं पश्यामश्चेत् अत्र महीपते एतद् सम्बोधनारूपं मह्याः पतिः। अत्र मही नाम पृथ्वी, पृथ्व्याः पतिः इति महीपति, महीपतिः सम्बोधनारूपे महीपते इति रूपम्। अत्र वस्तुतः राजा इति अर्थः। पुनः तदा ऋषिकेशम् इदं वाक्यम् आह। अत्र वस्तुतः वाक्यद्वयमस्ति। ऋषिकेशं तदा वाक्यमिदमाह महीपते। अत्र द्वितीयं वाक्यं सेनयोरुभयोर्मध्ये रथं स्थापय मेच्युत इति द्वितीयं वाक्यम्। अत्र प्रथमे वाक्ये तदा ऋषिकेशम् इदं वाक्यम् आह। एतद् वयं पूर्वतनश्लोके एव वयं दृष्टवन्तः। सः दार्थराष्ट्रान् सर्वान् दृष्ट्वा शस्त्रसम्पाते प्रवर्तमाने धनुः उद्यम्य तदा ऋषिकेशम् इदं वाक्यम् आह। पुनः द्वितीयं वाक्यं पश्यामः चेत् तत्र अच्युत। अत्र वस्तुतः एतद् वाक्यं साक्षात् अर्जुनेन उच्यते। अत्र अर्जुन उवाच इति आरभ्यते। सञ्जयस्य वादः समाप्यते। अत्र ऋषिकेशं तदा वाक्यमिदम् आह महीपते इत्यत्र सञ्जयस्य वादः समाप्यते। ततः परम् अर्जुनः वदति। अच्युत शब्दस्य पुनः सम्बोधनारूपं भवति अच्युत, हे अच्युत इति। पुनः अच्युतः इति कृष्णस्य अपरं नाम भवति। पुनः सेनयोः उभयोः मध्ये मे नाम मे रथं स्थापय। अत्र मे नाम मम रथं स्थापय इति अर्थः। अत्र अर्थः अवगम्यते। उभयोः सेनयोः मध्ये मम रथं स्थापयतु इति कृष्णं प्रति सः वदति। अत्र अच्युत शब्दः पुनः न च्युतः इति अच्युतः इति उच्यते। अत्र च्युत नाम अपगमनम् एव च्युतः इति उच्यते। द डीविएटिंग इस् च्युतः इति उच्यते।
अच्युतः इत्युक्ते यः न अपगच्छति इति सः अच्युतः इति उच्यते। इदानीं कस्मात् न सः न अपगच्छति, तस्मात् सः न अपतिष्ठति इति पृच्छामश्चेत् सच्चिदानन्दरूपात् नापगच्छति अथवा सः तथैव तां स्थितिं तथैव पालयति, तथैव भवति इति अर्थः। ब्रह्मणि एव अच्युतः भवति इति सः अर्थः तत्र गम्यते। So च्युतः नाम स्लिपिङ्ग्. So अच्युत means it doesn't slip from his position. So तथा अर्थः गम्यते। पुनः सेनयोः उभयोः मध्ये मे रथं स्थापय इति। अत्र पुनः एकम् अस्माभिः चिन्तनीयं। वस्तुतः इतः आरभ्य एव अर्जुनस्य वचः भवति। अत्र अस्मिन् क्षणे अर्जुनः रथस्य स्वामी अस्ति। पुनः कृष्णः तत्र रथस्य सारथिः अस्ति। अतः अयम् अर्जुनः वस्तुतः सारथिं प्रति सः आज्ञां करोति, मम रथं मध्ये स्थापयतु इति। सो अग्रे वयं पश्यामः चेत् अग्रिमेषु श्लोकेषु क्रमशः तत्र स्थानपरिवर्तनं भवति। अधुना अर्जुनः स्वामित्वेन भवति, कृष्णः सारथित्वेन भृत्यत्वेन भवति। परन्तु अग्रे वयं यदा वयं गच्छामः तदानीम् अग्रे पुनः द्वयोः मध्ये मित्रत्वं भवति, तद्वयं द्रष्टुं शक्नुमः। ततः परं द्वितीये अध्याये कृष्णः गुरुः भवति, अर्जुनः शिष्यः भवति। सो तथा परिवर्तनं क्रमशः भवति। Thank you all for watching this video online. If you have anything to ask or share, you can post them on the comment section below. If you like to join this live course, you can use the link given in the description for registration, and make sure that you meet the prerequisites of the course. And if you like this course, please like and share this course with others. And धन्यवादः, वयं पुनः मिलिष्यामः।